कंगाली ने घेरा हुआ है, दरिद्रता ने घर में पांव पसार रखे हैं, जिंदगी में कहीं भी कोई बात नहीं बन रही, यानी कि रुपए पैसे की कंगाली जिंदगी में हमेशा की तरह फिर से छा गई है। कभी आप भी धनवान हुआ करते थे, लेकिन आज आपसे मां लक्ष्मी रूठ गई हैं, तो उन्हें मनाने का आज का दिन बड़ा ही शुभ है, क्योंकि आज शुक्रवार है और शुक्रवार मां लक्ष्मी जी को समर्पित है। आज के दिन अगर इनके मंत्र का जाप किया जाए तो जीवन में दरिद्रता का नाश होता है, सुख संपत्ति आती है और मां लक्ष्मी की कृपा से सुख की प्राप्ति होती है। तो ऐसे में आप आज इस मंत्र के जाप को ध्यान से सुने, श्रद्धा से सुने और एकाग्र चित्त होकर मां लक्ष्मी से अपनी एक मनोकामना कहें। वही मनोकामना इस कमेंट बॉक्स में लिख दें। मां लक्ष्मी आपकी मनोकामना जरूर पूरी करेंगी और आप पर अपनी कृपा बरसाएंगी। बस ध्यान से इस मंत्र को पूरा सुने। तो देर न करते हुए आइए सुनते हैं शुक्रवार स्पेशल मां लक्ष्मी का महाचमत्कारी मंत्र। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावाह तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावाह तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावाह तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावाह तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावाह तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावाह तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषाणहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ। हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावह। तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावह। तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावह। तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावह। तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावह। तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावह। तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावह। तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावह। तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः। ॐ। हिरण्यवर्णां हरिणीं सुवर्णरजतैस्त्रजां चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो मावह। तामावाह जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम्। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै।